अथ तंत्रोक्तम देवी सूक्तम। नमो देव्यै महादेव्यै शिवाय सततं नमः। नमः प्रकृते भद्राय नियताः प्रणताः स्मताम्। रौद्राय नमो नित्याय गौर्यै धात्रै नमो नमः। ज्योत्सनाय चेन्द्ररूपिण्यै सुखाय सततं नमः। कल्याणाय प्रणतां वृद्धे सिद्धे कुर्मो नमो नमः। नैऋत्ये भूमितां लक्ष्मै सर्वाण्यै ते नमो नमः। दुर्गाय दुर्गपाराय साराय सर्वकारिण्ये ख्याते तथैव कृष्णाय धूम्राय सततं नमः। अतिसौम्यातिरौद्राय नतास्यै नमो नमः। नमो जगत्प्रतिष्ठाय देव्यै कृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतनेत्यभिधेये नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणाम् अधिष्ठात्री भूतानां चाखिलेषु भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः। चिद्रूपेण या कृष्मे तद्व्याप्यस्य जगत् नमस्तस्यै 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 नमो नमः। ईसुतासुरैः पूर्णभिः संस्यात् तथा सुरेण दिनेषु सेविता करोतु स नः शुभहेतीश्वरी शुभाणि भद्राणि अभियन्तु चापदः। या साम्प्रतं चोद्धदैत्यपितरैस्माभिरीशय च सुरैर्नमस्ते। या च स्मिता तत्क्षणमेव हन्ति नः सर्वापदो भक्ति विनम्रमूर्तिभिः। इति तन्त्रोक्तं देवी सूक्तं समाप्तम्।